अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। दिल्ली विधानसभा निर्वाचन प्रचारानुगुणं विशेष रविवासरः अद्य। प्रधानमन्त्री नरेन्द्र मोदी आर्के पुरम् इत्यत्र सम्बोधयेत् जनसभाम्। आप कांग्रेस इत्येतयोः दलयोः नेतारः अपि सज्जाः प्रबल प्रचारार्थम्। मुख्यमंत्री योगी आदित्यनाथः महाकुंभे वसंत पंचमी दिने जायमानस्य अमृतस्नानस्य सज्जतायाः विहितवान् समीक्षाम्। तेन अधिकारिणः विनिर्दिष्टाः न कथमपि क्वचित् च अवशिष्येत् त्रुटेः संभावना। संसदि श्वः संयुक्त संसदीय समित्या वक्फ संशोधन विधेयकानुगुणं ज्ञापितस्य प्रतिवेदनस्य प्रस्तुतिः। विपक्षी सांसदैः तावत् केषाञ्चन संशोधनानां विषये प्रकटिता अस्ति आपत्तिः। अन्ताराष्ट्रीय वार्तासु संयुक्तराज्यामेरिकीया सेना सोमालिया देशे विहितवती वायव्यम् आक्रमणम्। ISIS इत्येतेन सम्बद्धाः अनेके आतङ्कवादिनः व्यापादिताः। पेण्टागन् इत्येतत् पक्षतः वक्तव्यं न तत्रत्यः नागरिकः कश्चन आहतः इति। अथ क्रीडावार्तासु क्रिकेट क्रीडायाः महिलावर्गीयायाः अन्तर-19 विश्वचषक प्रतियोगितायाः निर्णायके द्वन्द्वे भारतीयदलं दक्षिणाफ्रीकादलसम्मुखम् अद्य कुआलालम्पुर नगरे। साम्प्रतं वार्ताः विस्तृतीकृताः। केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या ह्यः संसदि ऐषमः अर्थसङ्कल्पपत्रं प्रस्तुतवती। असौ अर्थसङ्कल्पपत्रप्रस्तुतिक्रमे अवदत् यत् अस्मदीया अर्थव्यवस्था जगतः प्रमुखार्थव्यवस्थासु सर्वतः तीव्रगत्या वर्धमाना। गत 10 वर्षेषु सविकासम् आधारभूतसंरचनादिकम् अस्माकं वैश्विकावधानम् आकृष्टवदस्ति इति। एतदवधौ भारतेन स्वीयाः क्षमताः विकासादिसम्भावनाः च वैश्विकपटलसमक्षं सर्वथा स्पष्टीकृताः। वस्तुतः सर्वेषां सहभागः समेषां विकासः च इति समुद्घोषानुगुणम् आगामिषु 5 वर्षेषु सर्वक्षेत्रीयं प्रवर्धनमस्ति प्रशासनाभीष्टम् इति वित्तमन्त्रिपदासीना उक्तवती। Economy is the fastest growing among all major economies. Our development track record for the past 10 years and structural reforms have drawn global attention. Confidence in India's capability and potential has only grown in this period. We see the next 5 years as a unique opportunity to realize Sabka Vikas, stimulating balanced growth of all regions. निर्मला सीतारामन्वर्या उक्तवती यत् प्रधानमन्त्री धनधान्य कृषि योजना इत्येषा कृषिजनपदानां विकासाय कश्चन विशेषः कार्यक्रमः। केन्द्रप्रशासनं तावत् राज्यप्रशासनैः सह युगपत् प्रधानमन्त्री धनधान्य कृषि योजना इत्येतां विशेषयोजनां प्रारभेत। विद्यमानयोजनानां तद्गत विशेषोपायानां समेकितप्रयासैः एतया योजनया शतसंख्याकाः जनपदाः विशेषतः लाभान्विताः भवेयुः इति तावत् योजनोद्देश्यं तदीयोद्घोषणक्रमे समक्षम् आयातम्। Prime Minister Dhan Dhanya Krishi Yojana, developing agri-districts program. Through the convergence of existing schemes and specialized measures, the program will cover 100 districts with low productivity, moderate crop intensity, and below average credit parameters. It aims to 1. Enhance agricultural productivity, 2. Adopt crop diversification and sustainable agricultural practices, 3. Augment post-harvest storage at the panchayat and block level, 4. Improve irrigation facilities, and 5. Facilitate availability of long-term and short-term credit. अर्थसङ्कल्पपत्र प्रस्तुतिक्रमे देशस्य नागरिकान् सम्बोधयन्ती वित्तमन्त्रिपदासीना निर्मला अवदत् यत् देशः केवलं भूखण्डः नास्ति, प्रत्युत देशः एषः अत्रत्य नागरिकैः सुविकासितः अस्ति। विकसितभारतस्य स्वप्नः देशस्य जनैः सम्मिल्य दृश्यते। स्वप्नं च एतं पूरयितुं सम्मिलिताः जनाः प्रभवेयुः। Meaning a country is not just its soil,
country is its people. In line with this, for us, Vikasit Bharat encompasses zero poverty, 100% quality good school education, access to high quality, affordable and comprehensive health care, 100% skilled labor with meaningful employment, 70% women in economic activities, and farmers making our country the food basket of the world. एतस्मिन् अर्थसङ्कल्पपत्रे प्रस्ताविताः विकासोपायाः 10 व्यापकक्षेत्रैः सम्बद्धाः सन्ति यत्र निर्धनानां, युवजनानां, कृषकाणां, महिलानां च समुन्नतस्थित्यै अधिकं ध्यानं दत्तमस्ति इत्यपि निर्मला सीतारामन्वर्या विज्ञापितवती। प्रधानमंत्री नरेंद्र मोदी अर्थसङ्कल्पपत्रस्य समुचितप्रस्तुत्यर्थं वित्तमन्त्रिपदासीनां निर्मला सीतारामन्वर्यां वर्धापितवान्। अथ प्रतिपादितवान् यत् भारतस्य विकासयात्राक्रमे महत्त्वपूर्णः पदक्रमः एषः इति। अर्थसङ्कल्पपत्रमेतत् सर्वेषां भारतीयानां स्वप्नान् पूरयेत् इति। आज भारत की विकास यात्रा का एक महत्वपूर्ण पड़ाव है। ये 140 करोड़ भारतीयों की आकांक्षाओं का बजट है। ये हर भारतीय के सपनों को पूरा करने वाला बजट है। हमने कई सेक्टर्स युवाओं के लिए खोल दिए हैं। सामान्य नागरिक विकसित भारत के मिशन को ड्राइव करने वाला है। ये बजट एक फोर्स मल्टीप्लायर है। यह बजट सेविंग्स को बढ़ाएगा, इन्वेस्टमेंट को बढ़ाएगा, कंजम्पशन को बढ़ाएगा और ग्रोथ को भी तेजी से बढ़ाएगा। मैं वित्त मंत्री निर्मला सीतारमण जी और उनकी पूरी टीम को इस जनता जनार्दन का बजट, पीपल्स का बजट, इसके लिए बहुत बहुत बधाई देता हूं। केन्द्रीय सूचना प्रसारण मंत्री अश्विनी वैष्णवः अपि ऐषमः उद्घुष्टाय अर्थसङ्कल्पपत्राय 10 अंकेषु 10 अंकान् प्रदत्तवान्। तेन उक्तं यत् अत्र समाजस्य सर्वेभ्यः अपि वर्गेभ्यः विशेषावधानं विहितमस्ति। दिल्ली विधानसभा निर्वाचन प्रचारानुगुणं दिवसः एषः विशेष रविवासरः सिद्ध्येत्। सर्वेषां दलानां नेतारः अद्य सबलं नाम प्रबलं प्रचारं कुर्युः। अद्य भाजपा इत्येतत् दलपक्षतः प्रधानमन्त्री नरेंद्र मोदी आर्के पुरम् इत्यत्र जनसभां सम्बोधयेत्। अथ आप कांग्रेस इत्येतयोः दलयोः नेतारः अपि स्वस्वदलार्थं प्रबलप्रचारकर्मणि संलग्नाः भवेयुः। राष्ट्रपति पदासीना द्रौपदी मुर्मुवर्या ह्यः नवदिल्ल्याम् ऐषमः विश्वपुस्तकमेलकम् उद्घाटितवती। ह्यः प्रभृति 9 दिवसान् यावत् पुस्तकमेलकम् एतत् आयोजितं भवेत् इति अवधातव्यम्। यस्मिन् 50तः अपि अधिकेभ्यः देशेभ्यः अन्ताराष्ट्रियलेखकाः वक्तारः च भागं गृह्णन्ति। यत्र च पुस्तकमेलायां 2सहस्राधिकप्रकाशकानां पुस्तकानि दृश्यमानानि भवेयुः। अत्र हि विश्वपुस्तकमेलके सहस्राधिकवक्तारः अथ 20 लक्षाधिकाः जनाः अपि आगताः भवेयुः इति अपेक्षते। अथ महाकुम्भसम्बद्धा वार्ता। महाकुंभ समायोजनक्रमे मौन्यमावस्यावसरे जातायाः दुर्घटनायाः कारणानि अन्वीक्षितुं न्यायिकायोगस्य दलं प्रयागराजस्य प्रवासे अस्ति। अपरत्र प्रयागराजे वाहनानां प्रवेशः फेब्रुवरी मासस्य 4 दिनाङ्कं यावत् पिहितः भविष्यति इति सामाजिकान्तर्जालमाध्यमप्रसारितान् मिथ्यासन्देशान् सर्वथा न्यक्कृत्य प्रयागराजस्य जनपदाधिकारी रवीन्द्रकुमार मन्दारः उक्तवान् यत् सामाजिकान्तर्जालमाध्यमप्रसारिताः ते सन्देशाः सर्वथा निराधाराः इति। तेन उक्तं यत् मार्गे यानि परिवर्तनानि विहितानि आसन् तानि सर्वाणि केवलानि मौन्यमावस्यावसरार्थमेव विधानि आसन्। एतेन सहैव ह्यः अथ 4 दिनाङ्के च कस्मिन्नपि मार्गे परिवर्तनं न विधीयेत। एतदतिरिच्य असौ विज्ञापितवान् यत् वसन्तपञ्चम्यवसरीयामृतस्नानकारणात् परं फेब्रुवरी मासस्य 2, 3 च दिनाङ्कयोः प्रयागराजे मार्गीयपरिवर्तनयोजना तावत् प्रवर्तिता एव भविष्यति।
आस्था महापर्वभूतं महाकुम्भमालक्ष्य निखिले देशे उत्साहमयं वातावरणमस्ति। कोटिकोटिभक्ताः पवित्रसङ्गमे स्नानार्थं धर्मनगरं प्रयागराजं प्रति सातत्येन आयान्ति। परमत्र आगम्यमानं विशालजनसमूहं दृष्ट्वा प्रयागराजस्य इलाहाबाद विश्वविद्यालयप्रशासनेन भक्तानाम् आवासव्यवस्थापनस्य दायित्वं स्वीकृतमस्ति। विश्वविद्यालयीयप्रशासनेन भक्तानां निवासार्थं वस्तुतः परिसरः उद्घाटितः अस्ति। एतदतिरिक्तम् इलाहाबाद विश्वविद्यालयसम्बद्धैः छात्रावासस्थैः छात्रैः भक्तेभ्यः भोजनादिसौविध्यमपि प्रापय्यमाणमस्ति। एतदतिरिक्तं राज्यप्रशासनेन अपि आहूतमस्ति यत् स्थानकेषु अनावश्यकसम्मर्दः न विधेयः अथ जनपदप्रशासनख्यापिताः निर्देशाः अपि विशेषतः अनुसर्तव्याः इति। साम्प्रतम् अन्ताराष्ट्रिया वार्ता। संयुक्तराज्य अमेरिकीया सेना सोमालिया देशे वायव्यमाक्रमणं विहितवती। एतस्मिन् वायव्याक्रमणे ISIS इत्येतेन सम्बद्धाः अनेके आतङ्कवादिनः व्यापादिताः। संयुक्तराज्य अमेरिका देशस्य पेण्टागन् इत्येतत् अभिकरणपक्षतः वक्तव्यं प्रकाशितम् अभवत् यत् एतेन वायव्याक्रमणेन न कश्चन सोमालिया देशवास्तव्यः साधारणः आहतः इति। साम्प्रतं क्रीडावार्ताः। क्रिकेट् क्रीडायाः 20-प्रतिविंशति प्रारूपपरायाः पञ्चस्पर्धा समन्वितशृङ्खलायाः पञ्चमी स्पर्धा अद्य मुम्बईनगरे भारत-इंग्लैण्ड्-दलयोः मध्ये क्रीड्येत। ध्यातव्यमस्ति यत् पुणेनगरे इंग्लैण्ड्-दलविरुद्धां चतुर्थीं स्पर्धां भारतीयदलं विजितपूर्वं चतुर्थ्यां स्पर्धायां भारतेन 15 धावनाङ्कैः विजयं लब्ध्वा शृङ्खलायां स्पर्धात्रयजयपरम् अग्रत्वमासादितमेव अस्ति। तावदद्य मुम्बईनगरे क्रीडिष्यमाणां पञ्चमीं स्पर्धामपि विजित्य भारतीयं दलं पञ्चस्पर्धा समन्वितशृङ्खलायां सप्रभुत्वं चतुस्पर्धाः जेतुं शक्नुयात् तथा अपरपक्षे इंग्लैण्ड्-दलं स्वसम्मानरक्षार्थं पञ्चम्यां एतस्यां स्पर्धायां जयं लब्धुं यथासामर्थ्यं प्रयतेत। क्रिकेट क्रीडानुरागिणः जानीयुः एव यत् महिलावर्गीयायाम् अन्तरेकोनविंशतिवर्षीयाणां विश्वचषकप्रतियोगितायां भारतीयदलेन उपान्त्यचक्रे इंग्लैण्ड्-दलं पराजित्य अद्य समायोज्यमाने निर्णायके द्वन्द्वे क्रीडितुं सन्नद्धमस्ति। प्रतियोगितायाः एतस्याः निर्णायिका स्पर्धा भारतीयदलस्य दक्षिणाफ्रीकीयदलस्य च मध्ये अद्य कुआलालम्पुरनगरे जायेत। प्रियाः वार्तावलीवीक्षकाः, वार्तावल्याः 870-400 संख्याकः अङ्कः भवद्भिः संस्कृतानुरागिभिः अद्य प्रातः 6:30 द्रष्टुं शक्येत इति वयं सविनयं सूचयामः। तावत् पश्यन्तु एतदङ्कसम्बद्धं लघुप्रचारचलच्चित्रम् एतत्। प्रकाशयति तत्परम् यत्र विश्वं भवत्येकनीडं निश्चित रूपेण प्रयाग रूपे एकस्मिन् नीडे समग्रं विश्वम् अति लघु रूपेण दृश्यते। परंपरा पातक हारी वेणी श्रीमत् प्रयागे जयति त्रिवेणी। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।